नमस्ते प्रिय प्रेक्षकः। अत्र ज्योतिषशास्त्रविषये कल्याणवर्मना रचितात् सारावली नाम ज्योतिषग्रन्थात् समुद्धृतः 18 अध्यायात् समुद्धृतः श्लोकः पञ्चग्रह योग निरूपण श्लोकः अहमत्र पठामि। भवन्तः श्लोकमिमं शृण्वन्तु। जलयन्त्रधातुपारद रसायनेषु अधिपडुः पुमान् भवति। येभिः प्रसिद्धकर्मा क्षितिसुध रवि जीव शुक्र असिदैः। अतः श्लोकस्य सारांशस्य अहं वदामि, भवन्तः शृण्वन्तु। योगेऽस्मिन् जातः जनः जलयन्त्रपडुः भवति। अत्र समासपदः एव जलयन्त्र धातु पारद रसायनेष्वधिपडुः समस्तपदः भवति। अत्र श्लोकस्य अन्ते पडुः इति पदं सर्वेभ्यः शब्देभ्यः सह वक्तव्यम्। अतः एव सः जलयन्त्रपडुः भवति। जलसम्बन्धी यान्त्रिकविषये सः पडुः भवति। एवं पडुः न प्रसिद्धकर्म च भवति। पडुत्वं कर्मविषये प्रागल्भ्यं च अस्य नरस्य विद्यते इत्यर्थः। अतः जलसम्बन्धी यान्त्रिकविषये सः अतिनिष्णातः, अस्य कर्मणि सः प्रसिद्धः भवति। अत्र कर्मकरान् नियुज्य कर्म कारयितुं सः निपुणः भवति इत्यर्थः। पुनः सः धातुपडुः भवति। सः स्वर्ण अथवा रजतसम्बन्धिनि धातूनां विषये सः अतिनिष्णातः भवति। अस्य कर्मणि प्रगल्भश्च भवति। अस्य कर्म विषये सुपर्विषन् सः सुपर्विषन् रीत्या 100 कर्मकरान् नियन्त्र्य कर्म कारयितुं सः समर्थः भवति इत्यर्थः। पुनः सः पारद विषयेषु समर्थः भवति। पारदः इत्यस्य रससम्बन्धिनि मेर्कुरी रससम्बन्धिनि यथाविधि धातवः संयोज्य अस्य मर्दनरीत्या स्वर्णस्य सुवर्णस्य अथवा रजकस्य कांस्यस्य च विमर्दनं कृत्वा नूतन आभरणविषये आसिड् सल्फ्यूरिक् आसिड् अथवा आसिड् प्रभृतीनां कर्मविषये सः अत्यन्तं प्रगल्भः भवति। अस्य प्रागल्भ्यं विद्यते। पुनः सः रसायनेषु अतिसमर्थः भवति। रसायनमित्यस्य संस्कृतभाषायाम् औषधस्य कर्मणि सः निपुणः भवति। औषधनिर्माणरहस्यम् अस्य जनस्य सम्यक् विजानाति। तस्मिन् विषयकर्मणि सः प्रगल्भः भवति इत्यर्थः। अतः एषः योगः सुयोगः भवति। समीचीनरीत्या एव कर्म कर्तुं सः जनः अतिशक्तः निपुणश्च भवति इत्यर्थः। अत्र नवीनकारकत्वं शुक्रस्य धर्मं भवति। श्लोकेऽस्मिन् अत्र पञ्चग्रहयोगे के के ग्रहाः आगच्छन्ति? सूर्यः, अङ्गारकः, शनिः, 3 पापग्रहाणि, 2 शुभग्रहौ गुरु शुक्रौ। अत्र शुक्रः नवीनकारकः भवति। अत्र धान्यानां मर्दनसम्बन्धिविषये आदित्यः अङ्गारकस्य समर्थः भवति। शनिः प्रेष्यजनः भवति, भृत्यः भवति। गुरुः अस्य मेनेज्मेण्ट् तले प्रगल्भः भवति। शुक्रः अस्य क्रयविक्रयकुशलः। अतः एव एषः योगः सुयोगः भवति। धन्यवादः।